श्रीनारायणस्तोत्रम् नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवोऽखिलमन्त्रगम्य तमादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितः सन् श्रुतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददोषशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां वृषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति। नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवोऽखिलमन्त्रगम्य तमादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितः सन् श्रुतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे
यणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददोषशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां मृषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति। नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवोऽखिलमन्त्रगम्य तमादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितः सन् श्रुतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददोषशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां मृषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति। नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवोऽखिलमन्त्रगम्य तमादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य
प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितः सन् श्रुतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददोषशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां मृषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवोऽखिलमन्त्रगम्य तमादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितः सन् श्रुतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददोषशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां मृषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां
तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवोऽखिलमन्त्रगम्य तमादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितः सन् श्रुतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददोषशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां वृषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति। नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवोऽखिलमन्त्रगम्य तमादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितः सन् श्रुतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददोषशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे
गुरुर्गुरूणां मृषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति। नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवोऽखिलमन्त्रगम्य तमादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितः संसृतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददोषशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां मृषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति। नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवोऽखिलमन्त्रगम्य तमादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितः संसृतिपारमेति
विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददोषशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां मृषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवोऽखिलमन्त्रगम्य तमादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितः सन् श्रुतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददोषशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां मृषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे
मंत्रात्मको मंत्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददो मुनिभ्यः मंत्राधिदेवोऽखिलमन्त्रगम्य तमादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितः सन् श्रुतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददोषशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां मृषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मंत्रात्मको मंत्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददो मुनिभ्यः मंत्राधिदेवोऽखिलमन्त्रगम्य तमादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितः सन् श्रुतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददोषशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां मृषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रं
भणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवोऽखिलमन्त्रगम्य तमादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितः सन् श्रुतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददोषशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां मृषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवोऽखिलमन्त्रगम्य तमादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितः सन् श्रुतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च
तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददोषशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां मृषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति। नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवोऽखिलमन्त्रगम्य तमादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितः सन् श्रुतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददोषशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां मृषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति। नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवोऽखिलमन्त्रगम्य तमादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य
प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितसन् श्रुतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददोषशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां मृषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददो मुनिभ्यः मन्त्राधिदेवोऽखिलमन्त्रगम्य तमादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितसन् श्रुतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददोषशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां मृषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति।